स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने उत्तम काव्यस्य यत् प्रकरणं वर्तते तस्य विषये विचारः भवति। यस्मिन् काव्ये आंतरालिके व्यंग्यार्थे चमत्कारजनकत्वं भवति, वाच्यापेक्षया अप्रधानत्वं च भवति, तत्काव्यम् उत्तमं वर्तते। अस्यैव नाम गुणीभूत व्यंग्यं वर्तते। इदं काव्यं मम्मटादिभिः मध्यमम् इति कथितम्। अस्य उदाहरणं राघव विरह ज्वाला इति श्लोकः वर्तते। एतद् विषये गतदिने यथा बुद्धिबलं विचारितम्। अद्य उत्तम काव्याधिकरणे विचारणीयः विषयः वर्तते अप्पय्य दीक्षितस्य मतस्य पंडितराज जगन्नाथेन कृतम् आलोचनम्। चित्रमीमांसायाम् अप्पय्य दीक्षितेन गुणीभूत व्यंग्य काव्यस्य इदम् उदाहरणं दत्तम्। तदेव उच्यते यत् तु चित्रमीमांसा कृता उक्तम्। चित्रमीमांसा नामकस्य ग्रंथस्य यः कर्ता अप्पय्य दीक्षितः तेन यत् उक्तम् तत् न तत्समीचीनं नास्ति इति दूरेण संबंधः वर्तते। चित्रमीमांसायाम् अप्पय्य दीक्षितेन किमुक्तम्? तदिह पंडितराजेन अनुद्यते। प्रहरविरतौ मध्ये वाहनस्ततोऽपि परेण वा किमुत सकले याते वाहनी प्रियत्वमिहैष्यसि इति दिनशतप्राप्यं देशं प्रियस्य यासतो हरति गमनं बाला लापैः सवाष्पगलज्जलैः। इदं पद्यं यत् वर्तते तत्र काचन
नायिका स्वनायकं पतिं प्रति वदति। नायिका ज्ञातवती यत् मम प्रियः श्वः प्रवासं करिष्यति, परदेशं गमिष्यति, अतः सा तद्विरहेण दूयमाना नायिका नायकं प्रति वदति। कथयति कि हे प्रिय, त्वं इह एष्यसि, इह अत्र गृहे, यस्मात् गृहात् त्वं परदेशाय प्रस्थातुं निश्चयं कृतवान्, तत्रैव त्वं एष्यसि, आगमिष्यसि। येन धातोः लृटि रूपम अस्ति, आगमिष्यसि। तो हे प्रिय, त्वं इह आगमिष्यसि। प्रत्यावर्तिष्यसे कदा? तत्प्रहरविरतौ, दिनस्य एकः प्रहरः, एकः यामः यदा विरतः भवति, समाप्तः भवति, तदा त्वम् आगमिष्यसि। प्रहर विरतेः अनन्तरं यदा आयास्यसि, तदा सम्यक् न स्यात्। किमपि अमंगलं घटेत, अहं न भविष्यामि त्वद्विरहे। वस्तुतः मुहूर्तमपि अहं जीवितुं नेच्छामि, किन्तु मया धैर्यं धृतम् यत् यदि परदेशं गच्छसि तदा त्वं गच्छ, किन्तु प्रहरस्य विरतौ एव स्वः गमिष्यसि। अतः सूर्योदयात् तस्य दिनस्य आरम्भः भवति, अतः सूर्योदय काले त्वया गन्तव्यं। पुनश्च एकः प्रहरः यदा समाप्तः भवति तदा त्वम् इह एष्यसि। पुनः अग्रे वदति, अथवा अधिकम् अहं धैर्यं धारयामि, तर्हि एतदेव वक्तुं शक्यते कि मध्याह्नकाले त्वम् इह एष्यसि। मध्ये वा अहनः, अहनः दिनस्य मध्ये वा त्वम् इह आगमिष्यसि। अहन शब्दः तस्य षष्ठ्याः एकवचनं वर्तते। तो अहनः मध्ये अर्थात मध्याह्न काले त्वम् इह एष्यसि। पुनः यदि तव विलंबः भवति तदा अमंगलम स्यात्। पुनः अपि नायिका
अधिकं धैर्यं धृत्वा कथयति पूर्वापेक्षाधिक धृतिः सति सा वदति ततोपि परेण वा कालेन अथवा मध्याह्नात् परः यः कालः वर्तते तेन कालेनापि भवता आगन्तुं शक्यते त्वम् आगमिष्यसि। पुनः अग्रे नायिका वदति अथवा किं वक्तव्यम् मम धैर्यस्य चरमः सीमा वर्तते। संपूर्णं दिनं यदा गमिष्यति तदा सायंकाले त्वम् अवश्यमेव इह एष्यसि। किमुत अथवा सकले अहनि दिने याते सति त्वम् इह एष्यसि। एवं प्रवत्स्यत् पतिका एषा नायिका वर्तते यस्याः पतिः इदानीं तु एतत् कथन समये तु पतिः तस्याः समीपे वर्तते किन्तु आगामिनि दिने प्रवासं स करिष्यति पतिः। अतः प्रवत्स्यन् पतिः यस्याः सा प्रवत्स्यत् पतिका एषा नायिका कथयति मम धैर्यस्य चरमः सीमा वर्तते। सकलं दिनं सकले दिने व्यतीते सायंकाले तु त्वया अवश्यम् एव आगन्तव्यम् इति नायिकायाः उक्तिः अस्ति। प्रहरविरतौ मध्ये वाहनः ततोपि परेण वा किमुत सकले याते वाहनि प्रियत्वम् इहैष्यसि। एवं सा जा बाला वर्तते 16 वर्ष देशीया अथवा नायिका मुग्धा या वर्तते सा बाला गमनं हरति प्रवास गमनं निषेधति। कैः तो आलापैः ईदृशैः आलापैः ईदृशैः वचनैः सा बाला गमनं हरति। कीदृशाः आलापाः सन्ति तत्सवास्पगलज्जलैः अश्रुरूपं वाष्परूपं गलत वर्तते निपतत वर्तते जलम येषु तैः आलापैः स्वनेत्राभ्याम् अश्रूणि प्रार्थयन्ति एषा बाला ईदृशैः आलापैः वचनैः गमनं हरति। कस्यत प्रियस्य गमनं हरति। कीदृशः स प्रियः वर्तते तो याशतः यातुम् इच्छतः या प्रापणे धातुः अस्ति तस्मात् सन प्रत्ययः वर्तते तो यातुम् इच्छन् यः अस्ति तो यास इति सनन्त धातुः
तस्मात् शत्री प्रत्ययः अतः ईयासतः गन्तुम् इच्छतः प्रियस्य गमनं सा हरति। कुत्र ईयासतः कथयति देशं स्थानं, कीदृशं स्थानं तो दिनशत प्राप्यम, दिनानां शतैः समूहैः प्राप्यम। अत्र शत शब्दः असंख्य वचनः समूहबोधकः। दिनानां शतानि यानि सन्ति तैः प्राप्यम। एष प्रियः तं देशं गन्तुम् इच्छति यस्य यं देशं प्राप्तुम् असंख्यानि दिनानि अतीतानि भवन्ति। पुनः तत्र गन्तव्यं, तत्र कार्यं कर्तव्यं, पुनः आगमनेपि असंख्यानि दिनानि व्यतीतानि भविष्यन्ति। अतः अतीव दूरं गमिष्यन् प्रियः ईदृशैः वचनैः नायिकया निषिध्यते त्वं न गच्छ। तो वाच्यार्थः वर्तते आलाप करणकः बालाकर्तृकः गमनकर्मकः हरणरूपः यः वर्तते अर्थः स वाच्यः अस्ति। बालया तादृशस्य प्रियस्य गमनस्य हरणं वाच्यार्थः अस्ति कि इति एवं इति आलापैः बाला सर्वास्पगलज्जलैः बाला प्रियस्य गमनं हरति। अत्र व्यङ्ग्यार्थः कः वर्तते तर्हि कथयति अप्पय दीक्षितः कि अत्र व्यङ्ग्यार्थः अस्ति नायिका व्यञ्जनया बोधयितुम् इच्छति सकलम् अहः परमावधिः। अन्तिमः चरमः अवधि वर्तते तव आगमनस्य सकलम् अहः सकलं दिनं। ततः परं प्राणान् धारयितुं न शक्नोमि। अतीते दिने यदा त्वं न आगमिष्यसि तदा अहं प्राणान् धारयितुं न समर्था, अर्थात् अहं मरिष्यामि इति व्यङ्ग्यार्थः यः वर्तते स व्यङ्ग्यार्थः वाच्यस्य साधकः अस्ति। व्यञ्जना द्वारा नायिका स्वमरण रूपम अर्थम बोधयित्वा प्रियस्य गमनं निषेधति। तब प्रियगमन रूपः यः वाच्यार्थः तस्य प्राणत्याग रूपः यः व्यङ्ग्यार्थः वर्तते आन्तरालिकः स व्यङ्ग्यार्थः साधकः अस्ति। अतएव उच्यते इत्यत्र इति यत्र अस्मिन् प्रहरविरतौ इत्यादि पद्ये सकलम् अहः परमावधिः वर्तते ततः प्राणान्
धारयितुं न शक्नोमि इति व्यंग्यम प्रियगमन निवारण रूप वाच्य सिद्ध्यंगम। प्रियगमन निवारण रूपम यत वाच्यम वर्तते, प्रियगमन निषेध रूपः यः वाच्यार्थः वर्तते, तस्य सिद्ध्या तस्य साधकत्वेन अंगम अस्ति। व्यंग्यम वाच्यम प्रति अंगम जातम। अतः वाच्य सिद्ध्यंग व्यंग्य नामा गुणीभूत व्यंग्य काव्य विशेषः अत्र अस्ति। इत्थं नायिकायाः मरण रूपः अर्थः अत्र व्यंग्यः। स प्रियगमन निषेध रूपस्य वाच्यार्थस्य साधकः, अतः वाच्यं प्रति अंगभूतः। अतः अत्रापि उत्तम काव्यत्वं पंडितराज मतेन स्वीकरणीयम्। अप्पय दीक्षित मतेन तु अत्र मध्यम काव्यत्वं गुणीभूत व्यंग्य काव्यत्वम् अस्ति। तन्न यत्तु चित्रमीमांसा कृशावुक्तं प्रहर विरतौ इति आरभ्य प्रियगमन निवारण रूप वाच्य सिद्ध्यंगम अतः गुणीभूत व्यंग्यम इति यदुक्तम तत् न समीचीनम। कथम? अत्र नायिका मरण रूपः यह व्यंग्यार्थः वर्तते। स व्यंग्यार्थः एव प्रियगमन निषेध रूपस्य वाच्यस्य साधकः नास्ति, अपितु नायिकायाः एतादृशी यानि वचनानि सन्ति कि प्रहर विरतौ अथवा दिन मध्ये अथवा ततः परेण अथवा सकले दिने याते त्वम् आगमिष्यसि, ईदृशाः नायिकायाः आलापाः ये अत्र सन्ति। यत्र आलापेषु वाष्पजलस्य अश्रुणः पतनं भवति, अश्रुधाराः प्रवाहयन्ति, सा नायिका एवं वदति। एतादृशः सवाष्पगलज्जलाः ये आलापाः सन्ति, वचनानि यानि सन्ति, तैः अपि गमन निषेध रूपस्य वाच्यस्य सिद्धिः संभवति। अतः वाच्यस्य साधकं केवलं व्यंग्यमेव नास्ति, वाच्यस्य साधकं वाच्यमेव वर्तते। सवाष्पगलज्जलैः आलापैः इत्यत्र तृतीया करणे वर्तते। तो गमन हरणं प्रति गमन निषेधं प्रति आलापानां करणत्वं तृतीयैव बोध्यते। तो वाच्येनैव गमन हरण रूप वाच्यस्य सिद्धिः अत्र संभवति। केवलेन मरण रूपेण व्यंग्येनैव वाच्यस्य सिद्धिः नास्ति। अतः अत्र
उत्तम काव्यत्वम अथवा गुणीभूत व्यंग्यत्वम न मंतुम शक्यते। राघव विरह ज्वाला इत्यत्र तु हनुमन्तं प्रति कपीनां कोपरूपः यः वर्तते वाच्यः स तु जानकी कुशला वेदन रूपेण व्यंग्यार्थे नैव सिद्ध्यति। तत्र कोपरूपस्य वाच्यस्य साधकः कश्चन अन्यः उपायः नास्ति। अत्र तु गमनहरण रूपः यः वर्तते वाच्यार्थः स तु आलापैः इति तृतीयया यत्र करणत्वं बोध्यते गमनहरणं प्रति ते वार्तालापाः अपि हेतवः गमनहरणस्य कारणानि भवन्ति। अतः अत्र व्यंग्यः यः वर्तते व्यंग्यार्थः तस्मिन् केवलम् अप्राधान्यं नास्ति। चमत्कारित्वं तु भवतु नाम, किन्तु अत्र नायिका कर्तृक प्राणत्याग रूपे व्यंग्यार्थे अप्राधान्यम एव नास्ति। अप्राधान्यम अपि भवितुम अर्हति। यतो हि नायकेन विचारितम् एषा मरिष्यति यतः अहं न गमिष्यामि, अथवा नायकेन एतदपि विचारितं भवेत् कि एवं एषा वदति मुग्धा रोदिति अतः न गमिष्यामि। इत्थम् अत्र वाच्यस्य साधकत्वं केवले नायिका कर्तृक प्राणत्याग रूपे व्यंग्ये एव नास्ति, अपितु आलाप रूप वाच्यार्थेपि वर्तते। तदेव अग्रे ग्रंथकृता प्रतिपाद्यते। तन्न सवास्पगलज्जलानां प्रहर विरतौ इत्यादि इत्याद्यालापानामेव प्रहर विरतौ इत्यादीनां आलापानामेव वचनानामेव विलापानामेव प्रिय गमन निवारण रूप वाच्य सिद्ध्यंगतया प्रिय गमन रूपम यत् वर्तते वाच्यम तस्य सिद्ध्या साधकत्वेन एतादृशां वाच्यानाम् आलापानाम् एव अंगतया व्यंग्यस्य गुणी भावाभावात्। व्यंग्यस्य गुणी भावस्य अत्र अभावः वर्तते। व्यंग्यं गुणीभूतम् अत्र नास्ति। यतो हि वाच्यं यदस्ति तत्तु आलाप रूपेण वाच्येनैव सिद्धम्। आलापैरिति तृतीयया प्रकृत्यर्थस्य आलापैः इति पदं वर्तते। तत्र आलापैः अत्र भिस् प्रत्ययः वर्तते। तृतीयाया बहुवचनं भिस् प्रत्ययः स प्रत्ययः अस्ति। पुनश्च
आलाप शब्दः प्रकृतिः अस्ति। तस्य आलापस्य आलापरूपायाः तस्याः प्रकृतेः यः अर्थः वर्तते, विलापरूपः वचनविशेषरूपः यः अर्थः अस्ति, तस्मिन्नेव अर्थे तृतीया विभक्त्या गमनहरणं प्रति करणत्वं द्योत्यते प्रतिपाद्यते। आलापाः एव करणानि, अत्र करणकारकानि क्रियासाधकानि क्रियायाः साधकतमानि करणानि आलापाः एव सन्ति। तृतीयायाः अर्थः यदि करणं क्रियते, व्यक्तिशक्तिवादः स्वीक्रियते, तर्हि आलापा भिन्नैः करणैः, आलापा भिन्नानि यत्र करणानि सन्ति, आलापा भिन्नम् एव अत्र वर्तते करणं। प्रकृत्यर्थस्य प्रत्ययार्थे अस्मिन् पक्षे अभेदेन प्रकारत्वं विशेषणत्वम् अत्र भवति। अब यदि तु कर्मत्वे शक्ति तर्हि आलाप निष्ठम यत् वर्तते कर्म करणत्वं, तृतीयायाः करणत्वे यदि शक्ति स्वीक्रियते तर्हि आलापाः ये सन्ति ते निष्ठत्व संबंधेन करणत्वे प्रत्ययार्थे विशेषणानि भवन्ति। प्रत्ययार्थ भिस् प्रत्ययार्थश्च करणत्वं गमन हरण क्रियायां विशेषणताम् इति उच्यते। आलापैः इति तृतीयया प्रकृत्यर्थस्य, प्रकृतिः आलाप शब्दः, तस्य यः अर्थः वर्तते वचन रूपः, तस्य हरण क्रियाकरणतायाः स्फुटं प्रतिपत्तेः, स्पष्टतया प्रतिपत्तेः प्रतीतेः ज्ञानात्। आलापै इत्यत्र तृतीयया स्फुटं प्रतीयते, स्पष्टतया ज्ञायते यत् हरण क्रियां प्रति प्रकृत्यर्थस्य आलापस्यैव करणत्वम् अस्ति। एवं आलाप रूपेण करणेन गमन कर्मकं हरणं संभवति। अतः व्यंग्ये तादृशं विवक्षितम् अप्राधान्यं नास्ति। पुनः शंकते यत् कथम न व्यंग्यस्य गमन हरणं प्रति कारणत्वं नास्ति, आलापानां हरणं प्रति कारणत्वं वा भवतु नाम, किंतु व्यंग्यम यत् वर्तते कि अहं मरिष्यामि, तो एतादृशः यः नायिकायाः अभिप्रायः तं ज्ञात्वा नायकः निवृत्तः भवेत्। अतः व्यंग्यम अपि वाच्यस्य साधकम् अस्ति। गमन हरण रूपस्य वाच्यार्थस्य
व्यंग्यम अपि साधकम अस्ति तर्हि व्यंग्य साधकत्वेन वाच्य साधकत्वेन इदं व्यंग्यम अपि गुणीभूतम् तदेव पूर्वपक्षे रूपेण उपस्थापयति पुनः निराकरोति न च व्यंग्यस्यापि प्राण त्याग रूपस्य व्यंग्यस्यापि वाच्य सिद्ध्यंगता वाच्यस्य गमन हरण रूपस्य वाच्यस्य सिद्धेः अंगता अस्ति अंगता अत्र संभवति अत्र प्रहर विरितौ इति पद्ये संभवति इति तथा उक्तम् अतएव अत्र तथा उक्तम् गुणीभूत व्यंग्यत्वम् अत्र मया प्रतिपादितम् अप्पय दीक्षितः वदेत् सकलमहः परमावधिः ततः परं प्राणान् धारयितुं न शक्नोमि इति यद् व्यंग्यं वर्तते नायिकायाः यः एतादृशः अभिप्रायः वर्तते व्यंजनावृत्त्या बुद्ध्यः सोऽपि गमनहरण रूप वाच्यार्थस्य साधकः वर्तते तस्मादेव कारणात् मया उक्तम् प्रिय गमन निवारण रूप वाच्य सिद्ध्यंगम अतः गुणीभूत व्यंग्यत्वम् अस्ति इति अप्पय दीक्षित पक्षतः वक्तुं शक्यते। तर्हि अप्पय दीक्षितस्य एतादृशोऽपि अभिप्रायः निराक्रियते न च व्यंग्यस्यापि वाच्य सिद्ध्यंगतात्र संभवति इति तथा गुणीभूत व्यंग्यम् अस्ति इति मया उक्तम् इति न वाच्यम् एवं अप्पय दीक्षितेन न वक्तव्यं भवति अथवा अप्पय दीक्षित मत समर्थकेन एवं कल्पना कर्तुं न शक्यते। कथम यदि अन्येन प्रकारेण सिद्धस्य वाच्यार्थस्य साधकत्वेन व्यंग्ये यदि अप्रधानता स्वीक्रियते गुणी भाव स्वीक्रियते वाच्यं प्रति तदा तु निशेषच्युत चंदनम इति यत् पद्यं वर्तते तत्रापि गुणीभूत व्यंग्यम् एव स्यात् किन्तु भवता अप्पय दीक्षितेन तु तत्र ध्वनित्वं प्रतिपादितम् तत्र उक्तं यत् तस्याधमस्य अन्तिकं त्वं न गता इति वाच्यापेक्षया रमणाय तदन्तिक गमनं यदस्ति व्यंग्यं तदेव प्रधानं वर्तते अतः ध्वनित्वं भवता स्वीकृतम् एतद्ध्वनित्वं तदैव संभवति यदा वाच्यस्य साधकम् अन्यदपि भवेत् व्यंग्यमपि भवेत्
तदा तु व्यंग्यस्य प्राधान्यं स्वीकर्तुं शक्यते। यदि प्राधान्यं न स्वीक्रियते तर्हि तत्रापि गुणीभूत व्यंग्यतापत्तिः स्यात्। निशेषच्युत चंदनम् इति पद्ये चंदनच्यवनादीनि यानि वाच्यानि सन्ति तानि स्नान रूपेण वाच्यार्थेनापि सिद्धानि सन्ति। पुनश्च एतानि चंदनच्यवनादीनि वाच्यानि उपभोग रूपेण व्यंग्येनापि संभवन्ति। अतः उपभोग रूप व्यंग्यजन्यतापि चंदनच्यवनादिषु अस्ति। एवं च स्नानजन्यतापि वर्तते। अतः अत्रापि प्रहर विरतौ इतिवत् उत्तम काव्यत्वमेव स्वीकरणीयम्। एवं तत्र तस्याधमस्यान्तिकम् अत्र अधम शब्दस्य वाच्यार्थः यः वर्तते अधमत्वम्। नायके अधमत्वस्य सिद्धिः नायिकायाः उपेक्षादिनापि संभवति। एवं च दूती संभोग रूपेण गर्हितेन कर्मणापि अधमत्वं संभवति। अतः उपभोग रूपोपि अर्थः दूती संभोग कर्तरि नायके विद्यमानस्य अधमत्वस्य साधकः भवति। एवं यदि उपायांतरेण सिद्धस्य वाच्यस्य साधकं यदि व्यंग्यं भवति तत्रापि गुणीभूत व्यंग्यं स्वीक्रियते तर्हि ध्वनित्वं कुत्रचित् न भवेत्। ध्वनित्वं निरवकाशं स्यात्। अतः एतादृशी व्यवस्था कर्तव्या यत् यत्र व्यंग्येनैव वाच्यस्य सिद्धिः तत्र गुणीभूत व्यंग्यत्वं स्वीकरणीयम्। यत्र तु उपायांतरेणापि वाच्यस्य सिद्धिः तत्र व्यंग्यस्य प्राधान्यं वाच्यापेक्षया स्वीकरणीयम्। यतो हि वाच्यः तत्र स्वस्वाधनाय व्यंग्यार्थं नियमेन निश्चयेन न अपेक्षते। यतः स उपायांतरेण सिद्धस्वरूपः भवति। एवं व्यवस्थायां कृतायां उत्तम काव्यस्य अर्थात गुणीभूत काव्यस्य विषयः भिन्नः भवति। ध्वनि काव्यस्य च विषयः भिन्नः भवति। यत्र अन्येन उपायेन सिद्धस्य वाच्यस्य साधकम् आन्तरालिकं व्यंग्यं भवति तत्र तस्य अप्राधान्यं न स्वीकरणीयम्।
प्रधानता वाच्यापेक्षया, अतः तत्र ध्वनि काव्यम एवं यत्र तु उपायांतरेण असिद्धस्य वाच्यस्य साधकम आंतरालिकम व्यंग्यम भवति, तत्र तु उत्तम काव्यता स्वीकरणीया, गुणीभूत व्यंग्यता स्वीकरणीया। तदेव उच्यते न च व्यंग्यस्यापि वाच्यसिद्धिं गतात्र संभवति इति तथा उक्तम् इति वाक्यम्। निशेषच्युत चंदनम इत्यादौ इव अधमत्व रूप वाच्य सिद्ध्यंगतया दूती संभोगादौ निशेषच्युत चंदनम इत्यादौ इव अधमत्व रूप वाच्य सिद्ध्यंगतायाः दूती संभोगादौ अपि संभवात्। दूती संभोगादौ अपि अधमत्व रूप वाच्य सिद्ध्यंगता संभवति। अतः गुणी भावा पत्ते, अतः तत्रापि उत्तम काव्यता एव स्वीकरणीया भवेत्। पुनः अग्रिमः ग्रंथः वर्तते यत् अस्तु वा ततः परम प्राणान् धारयितुं न शक्नोमि इति व्यंग्यस्य वाच्य सिद्ध्यंगतया गुणी भावः। अथवा भवतु नाम कथंचित् तुष्यतु दुर्जनः इति न्यायेन। नायिका कर्तृक प्राण त्याग रूपः यः व्यंग्यार्थः भवति स वाच्यस्य साधकः अस्ति, अतः वाच्य सिद्ध्यंगम स वर्तते इति कथंचित् स्वीकरणीयम्। कथं स्वीकरणीयम्? तर्हि गुरुमर्म प्रकाशः लिखति यत् वाच्याः ये आलापाः सन्ति तेषां कारणत्वम् अन्यम् अर्थं प्रति विवक्षितं भवितुम् अर्हति। एतादृशैः आलापैः नायिका वक्तुम् एतदपि अभिलषेत् यत् चिरकालं यावत् त्वं प्रवासे न भविष्यसि। तो आलापानां कारणता प्रवासे चिरकाल स्थिति निवारणं प्रत्यपि भवति। अतः अत्र गमन हरण रूपः यः वाच्यार्थः वर्तते तमेव वाच्यार्थं प्रति आलापानां कारणता नास्ति। अतः व्यभिचरिततया आलापानां गमनहरणं प्रति कारणता कल्पयितुं न शक्यते। तर्हि गमनहरणं प्रति किं कारणं? प्राणान् न धारयिष्यामि, प्राण परित्याग रूपः यः व्यंग्यार्थः स एव गमनहरण रूपस्य वाच्यार्थस्य साधकः अस्ति। आलापास्तु चिरं न स्थास्यसि त्वं
इति नायकस्य प्रवासे चिरकालस्थितिम् अपि साधयितुं समर्थाः सन्ति। आलापैः चिरकालिकी स्थितिः साध्या वर्तते। अतः व्यङ्ग्येनैव गमनहरणरूपः वाच्यार्थः सिद्ध्यति। अतएव मनसि अरुचिं निधाय पंडितराजेन उक्तम् अस्तु वा ततः परं प्राणान् धारयितुं न शक्नोमि इति। व्यङ्ग्यस्य वाच्यसिद्ध्यङ्गतया गुणीभावः भवतु न। अरुचिबीजं मर्म प्रकाशे प्रतिपादितं ननु सवास्प जल तदुक्तालापानां गमनोत्तर चिरकालावस्थिति निवारकतया अपि उपपत्तेः। अतः व्यङ्ग्य सहिता एव आलापाः अत्र वाच्यं साधयन्ति। केवलैः आलापैः केवलैः एवं क्रन्दनैः वचनैः विलापैः गमनस्य निषेधः साधयितुं न शक्यते। अतः अत्र प्राणपरित्याग रूप व्यङ्ग्येन विशिष्टाः ये सन्ति आलापाः तेषामेव आलापानां गमनहरणं प्रति कारणता अस्ति। तो व्यङ्ग्य विशिष्टाः आलापाः वाच्यस्य साधकाः। अतः व्यङ्ग्यस्य आलापद्वारा वाच्यं प्रति साधकत्वेन गुणीभावः अस्ति। केवलाः तथा विधाय आलापाः तु चिरकालिकस्थितिं प्रति अपि कारणानि भवितुम् अर्हन्ति। अतः ते अन्यथा सिद्धाः सन्ति, व्यभिचरिताः सन्ति। अतः अस्तु वा ततः परं प्राणान् धारयितुं न शक्नोमि इति व्यङ्ग्यस्य वाच्यसिद्ध्यङ्गतया गुणीभावः। किन्तु अत्र प्रहरविरतौ इति पद्ये नायकः वर्तते विभावः एवं नायिकायाः अश्रुपातः तथा आलापाः तथा क्रन्दनं विलपनम् अनुभावः अस्ति। प्रवत्स्यन् नायकः अत्र विभावः, आलम्बन विभावः। तस्य गुणादयः चेष्टादयः स्थानादयः उद्दीपन विभावाः सन्ति। वाष्पादयः अश्रुप्रभृतयः अनुभावाः सन्ति। एवं एतादृशेन वचनेन नायिकायाः चित्ते आवेगनामकः संचारी भावः प्रतीयते। अतः नायक रूपस्य विभावस्य वाष्पादि रूपस्य अनुभावस्य आवेगादि रूपस्य संचारी भावस्य च संयोगात् अत्र नायिकायाः नायकं प्रति
रतिः व्यज्यते सा रतिः वियोग कालावच्छिन्ना अस्ति नायिका विचारितवती अहं वियुक्ता भविष्यामि अतः विप्रलम्ब श्रृंगारः अन्ते व्यज्यते अतः विप्रलम्ब श्रृंगारम् आदाय अत्र तु ध्वनित्वं स्वीकरणीयम् एव इति ध्वनि काव्यस्य उत्तमोत्तम काव्यस्य एव इदम् उदाहरणं भवति। तदेव उच्यते तथापि नायकादेः विभावस्य वाष्पादेः अनुभावस्य चित्तावेगादेश्च संचारिणः संयोगात् अभिव्यज्यमानेन विप्रलम्भेन ध्वनित्वं को निवारयेत् प्रहरविरतौ इति पद्ये ध्वनित्वं केनापि निवारयितुं न शक्यते अर्थात् प्रहरविरतौ इति पद्यं यत् वर्तते तत्पद्यम् उत्तमोत्तम काव्यस्य उदाहरणम् अस्ति न तु उत्तम काव्यस्य। एवं पंडितराजेन अप्पय्य दीक्षितस्य मतम् आलोचितं कि प्रहरविरतौ इत्यत्र आन्तरालिक व्यङ्ग्यस्य भावता वाच्यं प्रति यः गुणीभावः कल्पितः उत्तम काव्यत्वं स्वीकृतं तत् न समीचीनं यतो हि अत्र वाच्यार्थः प्रकारान्तरेणापि सिद्धः वर्तते आलापेनैव सिद्धः वर्तते। अतएव प्रकारान्तरेण सिद्धेन वाच्येन यः व्यङ्ग्यः अर्थः बोध्यते स व्यङ्ग्यार्थः वाच्यापेक्षया प्रधानं भवति तत्र प्राधान्यं भवति इति सिद्धान्तः स्वीकरणीयः। अत्र टीकाकाराः वदन्ति तत्र नागेश भट्टेनापि उक्तम् यत् पार्यन्तिकं रसरूपं व्यङ्ग्यम् आदाय यदि अत्र ध्वनित्वं स्वीक्रियते तदा तु गुणीभूत व्यङ्ग्यस्य उत्तम काव्यस्य अवकाशः कुत्रापि न स्यात् यतो हि काव्ये सर्वत्र अन्ते रसे एव पर्यवसानं भवति। गुणीभूत व्यङ्ग्यं भवतु अथवा ध्वनि काव्यं भवतु निशेषच्युत चन्दनम् इति पद्यस्य पर्यवसानं विप्रलम्भ श्रृंगारे वर्तते। एवं च प्रहरविरतौ इत्यत्रापि विप्रलम्भ श्रृंगारे पर्यवसानं यदि स्वीक्रियते भवता ध्वनित्वं स्वीक्रियते तर्हि तु सर्वत्र ध्वनित्वम् एव स्यात् गुणीभूत व्यङ्ग्यस्य अवकाशः न स्यात्। अतः एतादृशं वचनं न समीचीनम्। गुणीभूत व्यङ्ग्यस्य उत्तम काव्यस्य निरवकाशतायाः आपत्ते काव्य प्रकाशे ग्राम तरुणं तरुण्या इत्यत्रापि गुणीभूत व्यङ्ग्यं प्रतिपादितं संकेत भंगः तत्र अस्ति। स संकेत भंगः अचमत्कारी वर्तते अप्रधानभूतः वर्तते अतः वाच्यस्यैव तत्र प्राधान्येन
गुणीभूत व्यंग्यत्वं स्वीकृतं, किन्तु तत्रापि यन्ते विप्रलम्ब श्रृंगारः प्रतीयते। अतः काव्य प्रकाश ग्रंथस्यापि विरोधः भवति पंडितराजस्य एतेन कथनेन। इत्थं रसचंद्रिकायाम् इत्थं गुरुमर्म प्रकाशे उक्तम् अस्ति। तदेव उक्तम् अस्ति, पंक्तिः वर्तते, आंतरालिक व्यंग्यम् आदाय एव ध्वनि गुणीभूत व्यंग्यादि व्यवहारस्य उपपद्यमानतया विप्रलम्भेन ध्वनित्वं को निवारयेत् इति चिन्त्यं विचारणीयम् अस्ति। अन्यथा ग्राम तरुणम् इत्यादि गुणीभूत व्यंग्यीय प्रकाशाद्युक्तानाम् उदाहरणानाम् अपि असंगत्यापत्तौ व्याकुली स्यात्। तत्रापि व्यंग्य संकेत भंगेन वाच्य मुख्य मालिन्या इत्यादि उक्तम् अस्ति। तर्हि आंतरालिकम् एव व्यंग्यम् आदाय ध्वनेः व्यवस्था अस्ति, गुणीभूत व्यंग्यस्य व्यवस्था अस्ति। यतः भवता आंतरालिकम् एव व्यंग्यम् आदाय अत्र उत्तमत्वस्य च व्यवस्था कार्या। अत्र चंद्रिकायामपि किमपि उक्तं तदिदानीं परित्यज्यते। मूलं तु स्पष्टं वर्तते। अत्र पंडितराजः विप्रलम्भ श्रृंगारम् आदाय प्रहरभीतौ इत्यत्र ध्वनित्वं साधयति, यत् नागेश भट्ट दृशा समीचीनं नास्ति।